ारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् अरवति विप्रपत्नी अनुग्रह तदच्च वृन्दावनतोदूरतो वनम् गतस्त्वम् गलु गो भगोकुलैः हृदन्तरे भक्तः परद्विचाङ्गना कदम्बकानुग्रहणाग्रहम् वहन् ततो निरीक्ष्य शरणे वन्ददे किशोरलोकम् क्षुदिदम् तृशाकुलम् अधूरतो यज्ञपरान्द्विचान् प्रति व्यसर्जयो दीदिरियाचनायतान् गदेष्वतो धाय तेऽपिदाम् कुमारकेष्वाधनयाचिषु प्रभो श्रुति स्थिरा अप्यभिनिन्युरसृतिम् न किञ्चिदूचुच्च महीसुरोत्तमाः अनादरात् किन्नदियो हि बालकाः समाययुर्युक्तमिदम् कियज्वसु चिरादभक्ताः गनुते महीसुराः कदङ्घि भक्तम् त्वयि तैः समर्प्यते निवेदयद्वम् गृहिणी जनाय माम् दिशेयुरन्नम् करुणाकुला इमाः इति स्मिधार्द्रम् भवतेरिता गताः ते दारका दारजनम् ययाचिरे ृहीदनाम्नि त्वयि सम्भ्रमाकुलाः सदुर्विधम् भोज्यरसम् प्रगृह्यताः चिरम् धृत त्वत् प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमायययुः विलोलपिञ्छम् चिकुदेकपोलयोः निदाय सहदं सहृदम् ससीमनि स्थितं भवन्दम् समलोगयन्दताः तथा च काचित् त्वदुभागमोध्यता गृहीतहस्तादयितेन यज्वना तदैव सञ्चिन्त्य विवेशकैवल्य महोकृतिन्यसौ आधाय बोध्यान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोच्छतीर्गृहम् विलोक्ययज्ञाय विसर्जयन्निमाह जगर्तभर्तृन्नपि ता स्वगर्हणान् निरूप्य दोषम् निजमङ्गनाजने विलोक्यभक्तिम् च पुनर्विचारिभिः प्रबुद्धतत्त्वयिस्त्वमभिष्टुतो द्विचैः मरुत्पुरादिश निरुन्धिमेकदा सर्वत्र गोविन्दनाम सङ्गीर्तनम् गोविन्दा गोविन्द नारायणा अखिलगुरो भगवन्नमस्ते हरे कृष्णा उर्वायुरप्पा नारायण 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 लोका समस्ता सुखिनो लोका समस्ता सुखिनो लोका समस्ता सुखिनो बवल्डु കൃഷ്ണ ഗുരുവായൂരപ്പ